श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 57 प्रलम्बासुरवधः। रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावगनिधनस्पृहयालुः गोपमूर्तिरदयाडुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धम् आरब्धाः गोपान् विभज्य तन्वन् संघं बलभद्रगं भवत्कमपि त्वद्बलभीतं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूथकं स्वदैततरं श्रीदामानम् अथत्थाः पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपात् सहि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखम् आलोक्य दूरतो रामः विगतभयो दृढमुष्ट्या भृशदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलम् आलिलिङ्गितः प्रेम्णा तावन्मिळतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेवम् आरचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्रीहरये नमः।